ओम केशवाय नमः। ओम माधवाय नमः। ओम नारायणाय नमः। ओम गोविंदाय नमः। हस्तप्रक्षालनम्। संकल्प। ओम विष्णुर्विष्णुअदः मम सर्वारिष्ट निरसन पूर्वक सर्व पापाक्षर्थे मनसेप्ति सेप्सित फल प्राप्त पूर्वक श्रुति स्मृति स्फुरणोक्त फल प्राप्त्यार्थ श्री साम सदा शिव प्रीत्यर्थ भगवन्तः श्री साम सदा शिवस्य पूजनमः करिष्ये तदं गत्वेन कार्यस्य निर्विघ्नतया सिद्ध्यर्थ आद्यो गणेशाम्बिक्योः पूजनं करिष्ये। ओम विष्णु श्री राम सदाशिवाय पारद स्त्री भगवत शाम सदाशिव पूजनम करिष्ये। ओम गौरी स्मरणम्। ओम गणेशाय स्मरणम्। गजाननं भूतगणादिसेवितं कल्पितजम्बुचारुफलभक्षणम् उमासुतमशोकविनाशकारकं नमामि विघ्नेश्वर जगपादपङ्कजं। विघ्नेश्वराय वरदाय सूर्याय लंबोदराय सकलाय रिक्ताय नागान्नासुते गौरीसुताय गणनायक नमो नमस्ते। ओम गणपते नमः गणपते नमः गणपते नमः। गौरी स्मरणम्। नमो देवे महादेवे शिवाय सत्यं नमः। नमः प्रकृते भद्राय नियतां प्रणतां स्मताम त्वं वैष्णवी शक्ति विनरन्नत्वीर्या विश्वस्य बीजपरमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वे प्रसन्ना भुवि मुक्तिहेतु। ॐ गौरी महागौरी माताये नमः। ॐ नन्दीश्वर पूजनम्। आयं गौः कृष्णीक्रमिद सदनमातरं पुरः पीतरं च प्रयत्सवः। ॐ प्रैतुवाजे कनिगदन्ना नदत्यासपवः पत्वा भरग्नेन पूरीशं मापाद्यापुषः पुरा। ॐ नन्दीश्वराय नमः। ॐ वीरभद्राय पूजनम्। ॐ भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गस्तुतवाः हस्तनो विरव्यसेमहि देवहितं यदायुः। भद्रो नो यज्ञिरावुतो भद्रारातिः सुभग भद्रो यद्वरः भद्रावुतः प्रशस्तवः। ॐ वीरभद्राय नमः। ॐ कार्तिकेय पुंज नमः। यदकन्दः प्रथमं जायमान उद्यसमुद्रादूतवापुरी सात स्तेनस्य पक्षा हरिण्यस्य बाहु उपस्तुत्यं मही जातं ते अवर्णा। ओम कार्तिकेय नमः। ओम कुबेरपुञ्जनं कुविदङ्गयवमन्तो यम चिद्यदादान्त्यनुपूर्ववीयूय इहे ऐसाम कृणुहि भोजनानि अभयं बहिर्सो नमः युक्ति यजन्ति। ओजस्व मे सहस्व मे आत्मस्व मे तनुश्च मे शर्मस्व मे वर्मस्व मे अग्नि च मे अस्ति च मे परुषि च मे शरीराणि च मे आयुश्च मे जरा च मे येन यज्ञं कल्पे कल्पान्त। ओम कुबेर देवतायेभ्यो नमः। ओम सर्पभोजनम्। ओम नमोस्तु सर्पेभ्यो एके च पृथ्वी विमनु ये अंतरिक्षे ये देवी तेभ्यः सर्पेभ्यो नमः सर्पदेवताभ्यो नमः। ओम ब्रह्मदेवता भोजनं मूर्तिः स्मृत तमोहरा सहचरी वाचां परदेवता व्याहाराः श्रुतयः कुटुम्ब कमिदं विश्वचरस्थावरं यस्येतच्छोतिमूलमूलकतया सन्नसीतप्रक्रियं स्वारम्भं भगवतं मन्तरं हितं रहितं ब्रह्माणि मिदामहे। ओम ब्रह्मदेवताय नमः। ओम विष्णुदेवता पूजनम्।
शान्ताकारं भुजगशयनं ब्रह्मनाथं सुरेशं विश्वाधारं गगनशयनं मेघवर्णं सुमागं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। ओम विष्णुदेवताएभ्यो नमः। પારદેશ્વર મહાદેવ ભગવાનનો અભિષેક દૂધ દહીં ઘી દ્વારા ઓમ દુગ્ધ સ્નાનમ ઓમ પયસ પૃથ્વ્યામ પયસદીષુ પયો દિવ્યંતરિક્ષે પયોદાહ પયસ્વતી પ્રદિશ સંતુ મયમ કામધેનુરસમદુદ્ભુતમ સર્વેષા જીવનમ પરમ પયમ પાવનમ યજ્ઞહેતુજ પયમ સ્નાનમ સમર્પિતમ પયમ સ્નાનમ સમર્પયામિ પયમ સ્નાનમ સમર્પયામિ પયમ સ્નાનમ સરમ સમર્પયામિ દુગ્ધ સ્નાનમ સમર્પયામિ. ઓમ દધિ સ્નાનમ ઓમ દધિ ગાભણો અકારિશમ જિષ્ણુરવશ્ય વાર્જિનઃ સુરભીનો મુખા કરત પ્રણ આયુગુંસિતારિષત પયસસ્તુ સમુદદ્ભુતમ મધુરાંબલ શશી પ્રભમ દદ્યાનિદમ મયા દેવ સ્નાનાર્થે પ્રતિગૃહતામ. ઓમ દધિ સ્નાનમ સમર્પયામિ ઓમ દધિ સ્નાનમ સમર્પયામિ ઓમ દધિ સ્નાનમ સમર્પયામિ ઓમ દધિ સ્નાનમ સમર્પયામિ. ઓમ ધૃત સ્નાનમ ઓમ ધૃતમિમીક્ષે ધૃતમવશ્ય યોનિર્ધૃતે શ્રિતો ધૃતમવશ્ય ધામ અનુસ્વદમાવ માદયશ્વ સ્વહા કૃतं વૃષભવક્ષી હવ્યમ નવનીત સમુદદ્ભુતમ સર્વસંતોષકારકમ ધૃतं તૃભ્ય પ્રદશ્યામિ સ્નાનાર્થ પ્રતિગૃહતામ. ઓમ ધૃतं સ્નાનમ સમર્પયામિ ઘીના અભિષેક. ઓમ ધૃतं સ્નાનમ સમર્પયામિ ધૃतं સ્નાનમ સમર્પયામિ. મધ દ્વારા ભગવાનને સ્નાન કરાવીએ. ઓમ મધુવાત ઋતુયાતે મધુક્ષરંતિ સિંધવઃ મહારદ્વીન સંતોષ ઔષધિ મધુન મુક્તો સસો મધુત્પાર્થિવ કુંગ્રજઃ મધુદ્યોરસ્તુ ન પિતા મધુમાનો વનસ્પતિર્ધૂમા અસ્તુ સૂર્ય મહારદ્વી ગાવો ભવન્તુ નઃ. ઓમ મધુસ્નાનમ સમર્પયામિ મધુસ્નાનમ સમર્પયામિ મધુસ્નાનમ સમર્પયામિ. ઓમ શર્કરા સ્નાનમ ઓમ અપાગું રસમુદ્રયશગું સૂર્યે સંત ગુગ સમાહિતમ અપાગું રસસ્યો રસસ્તંભો ગૃહમિતમ મૂપયામ ગૃહીતો અસિન્દ્રાય ત્વાજુષ્ટમ ગૃહામેશ તે યોનિરિન્દ્રાય ત્વાજુષ્ટમમ ઇક્ષુરસ સમુદદ્ભુતામ શર્કરા પૃષ્ટિદામ શુભામ મલાપહારિકામ દિવ્યમ સ્નાનાર્થે પ્રતિકૃતામ. ઓમ શર્કરા સ્નાનમ સમર્પયામિ. ઓમ પંચામૃત સ્નાનમ ઓમ પંચનદ સરસ્વતીમપિયંતિ શસ્ત્રોતસઃ સરસ્વતી તુ પંચદાસો દેશે અપવરિસ્ત પંચામૃતમયાનિતમ પયોદધિ દધિ ધૃતમ મધુ પંચામૃતનિતમયાનિતમ પયોદધિ ધૃતમ મધુ શર્કરા સમાયુક્તમ સ્નાનાર્થે પ્રતિકૃતામ. ઓમ પંચામૃત સ્નાનમ સમર્પયામિ ઓમ પંચામૃત સ્નાનમ સમર્પયામિ ઓમ પંચામૃત સ્નાનમ સમર્પયામિ. ગંધોદક સ્નાન ગુલાબ જળ દ્વારા ભગવાનને અભિષેક કરીએ. ઓમ ગંધોદક સ્નાનમ અંગું સુનાતે અંગું સુ પૃચ્છતામ પરુષા પરુ ગંધસ્તે સોમ ભવતો મદાય રસો અચ્યુતઃ મલયાંચલ સમદદ્ભુતમ ચંદનેન વિનિહ શ્રુતમ
इदं गन्धोदकस्नानं कुङ्कुमाक्ता चक्रुहताम् ॐ गन्धोदकस्नानं समर्पयामि ॐ गन्धोदकस्नानं समर्पयामि। હવે ભગવાનને શુદ્ધ જળ એટલે કે ગંગા જળથી સ્નાન કરાવીએ। ॐ शुद्धोदकस्नानं समर्पयामि। ॐ शुद्धवालः सर्वशुद्धवालो मणिवालस्तयास्मिनः श्वेतय श्वेताक्षरो अरुणस्ते रुद्राय पशुपते करणायाम अवलिप्ता रुद्रा नभोरूपा पार्जान्याय गंगा यमुना गोदावरी सरस्वती नर्मदा सिंधु कावेरी स्नानार्थे प्रतिगृताम्। ॐ शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानं समर्पयामि। ॐ भूर्भुवः स्वः भगवते सां सदाशिवाय नमः। ॐ भूर्भुवः स्वः भगवते सां सदाशिवाय नमः शिवाय। ॐ भूर्भुवः स्वः भगवते सां सदाशिवाय पारदेश्वराय नमः। पयं स्नानं समर्पयामि पयं स्नानं समर्पयामि पयं स्नानं समर्पयामि। ॐ शुद्धोदकस्नानं समर्पयामि ॐ शुद्धोदकस्नानं समर्पयामि। ॐ आचमने अन्ते ॐ स्नानान्ते आचमनीं जलं समर्पयामि। ॐ स्नानामन्ते आचमनी जल समर्पयामि। ॐ नमः शिवाय। હવે ભગવાનને ચોખ્ખા પાણીથી ધોવડાવી અને આપણે શણગાર માટે સજ્જ કરીએ। ઓમ નમો શિવાય ઓમ નમઃ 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 શિવાય ओम नमः शिवाय ओम नमः शिवाय और बोले नमो शिवाय ओम नमः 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 शिवाय। ओम आसनं प्रतिगृह्णाम् ओम आसनं समर्पयामि आसनं प्रतिगृह्णाम्। ओम नमः शिवाय ओम नमः शिवाय। ॐ वस्त्रं समर्पयामि ॐ युवासु वासः परिवेदयाकातसु श्रेया न भवति जायमानः त्वं धीराजसः कवय उन्नयन्ति स्वाध्यायोरु मनसा देवयन्तः शीतवातोक्षणसन्त्राणं लज्जाया रक्षणं परं देहालङ्कारं वस्त्रमतः शान्ति प्रयच्छ मे। ॐ वस्त्रं समर्पयामि। ॐ सुजातो ज्योतिषास शर्म वरुधमा सदस्तवः वासो यज्ञे विश्वरूप गुंग स्वयं यश्व विभावसो यस्याभावेन शास्त्रोक्तं कर्म किच्यन्ति सिद्ध्यति। उपवस्त्रं प्रयच्छामि कर्म सर्वकर्मोपकारकम्। ॐ उपवस्त्रं समर्पयामि। ॐ यज्ञोपवीतं परमपवित्रं प्रजापतेर्यत्सहजं पुरुस्तात आयुष्यमग्र्यं प्रतिमुच्य शुभ्रं यज्ञोपवीतं बलमस्तु तेजः नवविसन्धुभिर्युक्तं त्रिगुणादेवतामयम् उपवीतं मया दत्तं गृहाणां परमेश्वरम्। ॐ यज्ञोपवीतं समर्पयामि। ॐ त्वां गन्धर्वा अखन्नस्तमिन्द्रस्तवां बृहस्पतिः त्वामौषधे सोमो राजा विद्वान् यक्षमादमुच्यन्त। श्रीकदं चन्दनं दिव्यगन्धादिषु मनोरविलेपनसुरश्रेष्ठचन्दनं प्रतिगृह्णाम्। ॐ चन्दनं समर्पयामि ॐ चन्दनं समर्पयामि मम आत्मने चन्दनं समर्पयामि।
ॐ अक्षन्नमीमदन्त ह्यव्यप्रियाय दूषत अस्तोषत स्वभावनो विप्रादविष्टामति योजान्विन्द्रा ते हरि अक्षतास्य सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिता मया निवेदिता मद्दत्तां भक्ता गृहाणां परमेश्वरम् अक्षतां समर्पयामि अक्षतां समर्पयामि ओम अक्षतां समर्पयामि ओम अक्षतां समर्पयामि अक्षतां समर्पयामि ओम औषधीय प्रतिमूर्ध्वं पुष्पवतीय प्रसूवरिः अश्वायीव सजित्वरी विरुतः पार ईष्णवः माल्यादीनि सुगन्धिनी मालत्यादीनि वे प्रभो मया उतानि पुष्पाणि पूजार्थ प्रतिकृतां पुष्पं समर्पयामि ॐ काण्डात् काण्डात् पर्वन्ति परुषः परुषस्परी एवानो दुर्वे प्रतनून सहस्रेण शतेन च दुर्वाहुपुराण सुहरितानमृतान् मण्डलप्रदान आनिस्तास्तव पूजार्थ गृहाणां गणनायकः ॐ दुर्वां समर्पयामि ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय बिल्वपत्राणि ॐ नमो बिल्विने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुदुम्भव्याय चाहन्याय च ॐ बिल्वपत्र समर्पयामि ॐ नमः शिवाय ॐ सिन्दूरीव प्राध्वने सुदनाशोवातप्रमीह पतयन्ति यय्याः द्रुतस्य धाराय रुषोन्वाचि काष्ठाभिन्ननु प्रमीभिः पिन्वमानः सिन्दूरं शोभनं रक्तं सौभाग्यं सुखवर्धनं सुपदं कामदं चैव सिन्दूरं प्रतिगृहतां सिन्दूरं समर्पयामि ओम सुगंधि द्रव्य समर्पयामि ओम त्र्यंबकमियामि सुगंधि पुष्टिवर्धनम् उर्वारुकमे बंधनात् मृत्युर्मोक्षैमामृता ओम दिव्यगन्धसमायुक्तं महापरिमलाद्भुतं गन्धद्रव्यभिदं भक्त्या दत्तां वे परिगृहताम् ओम सुगंधि द्रव्य समर्पयामि ओम प्रसत्य भस्मना योनिमपश्व ओम प्रसत्य भस्मना योनिमपश्व पृथ्वीमग्ने सृगृंक्षुज्य मातृभिस्तं ज्योतिष्मान पुनरासदः सर्वपापहरं भस्म दिव्यज्योतिसमप्रभं सर्वक्षेमकरं पुण्यं गृहाणां परमेश्वरम् ॐ शां सदाशिवाय नमः भस्मं समर्पयामि ॐ शुभं करोतु कल्याणम् आरोग्यधन सम्पदा शत्रुबुद्धिविनाशाय दीपज्योति नमोऽस्तुते ॐ अग्निर्ज्योति ज्योतिर्यग्नि स्वाहा सूर्यज्योति ज्योतिर्सूर्य स्वाहा अग्निर्वर्च ज्योतिर्वर्च स्वाहा सूर्यवर्चो ज्योतिर्वर्च स्वाहा ज्योतिः सूर्य सूर्यज्योतिः स्वाहा भक्त्यादीपं प्रयच्छामि देवाय परमात्मने त्राहि मां निर्याद घोराद दीपज्योति नमोऽस्तुते ॐ दीपं समर्पयामि ॐ दीपं समर्पयामि ॐ दीपं समर्पयामि ॐ दूरसि दूर्वतं दूर्व यो यस्मान् दूर्वन्तीदं दूर्ववयं दूर्वं दो देवानामसि वैदं गुं सस्नितं प्रपृतं जुष्टतं देवभूतं वनस्पतिरसो यत्पूज्यो गन्धाद्यो गन्धमुत्तम आपरे सर्वदेवानां धूपोऽयं प्रतिकृतां धूपं समर्पयामि ॐ धूपं समर्पयामि ॐ नैवेद्यं समर्पयामि ॐ नाप्यासीदन्तरिक्षगुं शृणोत्योः समर्वर्तत पदभ्यां भूमिर्दिशः
रोता तथा लोकाः कल्पनयन् शर्कराखण्डखाद्यानि दधि क्षीरदुतानि च आहारां भक्ष्यभोज्यं च नैवेद्ये प्रतिकुरुताम्। ॐ नैवेद्यं समर्पयामि। नैवेद्यं समर्पयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा। ॐ नैवेद्यं समर्पयामि। ॐ नैवेदयन्ते आत्मनि जल समर्पयामि। ॐ नैवेदयन्ते आत्मनि जल समर्पयामि। ॐ अङ्गुं सुनादे अङ्गुं सुः पृच्छतां परुषा परु गन्धस्ते सों भवतु मदाय रसो अच्युतः चन्दनं मलयोद्भुतं कस्तूर्यादिश सम्भविदं करोदवर्तकं देवं गृहाणां परमेश्वरं करोदवर्तं समर्पयामि। ॐ ऋतुफल समर्पयामि। ॐ या फलनिर्या फला पुष्पायास्य पुष्पिणीः बृहस्पतिः पशुनास्तास्तनो मुच्यन्वतः सः इदं फलं मया देवं स्थापितं पुरतस्तव तेन मे सफलवाप्तिर्भवेत् जन्मनि जन्मनि। ॐ ऋतुफल समर्पयामि। ॐ मुखवास समर्पयामि। ॐ यत्पुरुषेण हविषा देव यज्ञमतद्वत् वसन्तो अस्यासि दाज्यं ग्रीष्म इदमः शरद्ववि पूगीफलं महादेव्यं नागवल्लीधरे युतं एलादिचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्णाम्। ॐ मुखवास समर्पयामि। ताम्बूलं समर्पयामि। ॐ दक्षिणाम्। ॐ हिरण्यगर्भ गर्भ समर्वर्ताग्रे भूतस्य जातः पतिरेकयासित सदाधार पृथ्वीं द्यामुते मां कस्मै देवाय हविषा विधेम। हिरण्यगर्भगर्भस्थं हेमबीजं विभावसो अनन्तपुण्यदं पुण्यफलदमतः शान्ति प्रयच्छ मे। ॐ दक्षिणां समर्पयामि। અહીંયા ભગવાન પારદેશ્વર મહાદેવનો આજે શિવરાત્રિ નિમિત્તે અભિષેક અને શણગાર પૂરો થાય છે. અસ્તુ. જય ભગવાન ભોળાનાથ. ભૂલચૂક થઈ હોય તો માફ કરજો. જય મારા વાલા. ભગવાનની કપૂરથી આરતી ઉતારીએ. કપૂર ગૌરમ કરુણાવતારમ સંસારસારમ ભુજગેન્દ્રારમ સદા વસંતમ હૃદયારવિંદે ભવમ ભવાની સૈદમ નમામિ. મંગલમ ભગવાન વિષ્ણુ મંગલમ ગરુડધ્વજ મંગલમ પુંડરીકાક્ષ મંગલાય તનોહરિ સર્વમંગલમાંગલે શિવે સર્વાર્થસાધિકે ગણેશંબકે ગૌરી નારાયણી નમોસ્તુતે. બ્રહ્મા મુરારે ત્રિપુરાંધકારે ભાનુસદેવો મિદુદો બુધસ્ય ગુરુશુક્ર શનિરાહુ કેતૌ સર્વે ગ્રહા શાંતિકરા ભવન્તુ. સર્વે ગ્રહા શાંતિકરા ભવન્તુ. સર્વે ગ્રહા શાંતિકરા ભવન્તુ. પારદેશ્વર મહાદેવનો જય. આદિશક્તિ ચામુંડા માતનો જય. નમઃ પાર્વતી પતે હર હર મહાદેવ. અંતે ભગવાનની કંઈ પૂજામાં ભૂલ થઈ ગઈ હોય તો માફી માગીએ છીએ ભગવાન અમે પારદેશ્વર મહાદેવ. અત ક્ષમાપનમ. आहवान न जानामि तवर्चनं पूजा चैव न जानामि क्षमस्व परमेश्वरम् अन्यथा शरणं नास्ति तमेव शरणं मम.
तस्मात् कारुणभावेन रक्षस्व परमेश्वरं गतं पापं गतं दुःखं गतं दारिद्र्यमेव च आगता सुखसम्पत्ति पुण्योऽहं तव दर्शनात् मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरं यत्पूजितं मया देवं परिपूर्णं तदस्तु मे यत् अक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वक्षम्यतां देव प्रसीद परमेश्वरम् अपराधसहस्राणि खिच्यन्ते अनिस्मया दासोऽयम् इति मां मत्वा क्षमस्व परमेश्वरं तमेव माता च पिता तमेव बन्धु च सखा तमेव विद्या द्रविणं तमेव सर्वं मम देवदेवम् कायेन वाचा मनसेन्द्रिय वा बुद्धात्मने वा प्रकृतिस्वभावात् करोमि यद्यत्कलं परस्मै सदा शिवयेति समर्पयामि। ओम भूर्भुवः स्वः भगवते साम सदाशिवाय पारदेश्वराय नमो नमः। क्षमापूर्वकं प्रार्थनापूर्वकं नमस्कारं समर्पयामि। नमः पार्वतीपते हर हर महादेव। ओम महादेव शिव शंकर शंभो उमाकांत हर त्रिपुरारी मृत्युंजय वृषभ जप सुलेन गंगाधर मुड़मड़ मारे हर शिव शंकर गौरीशं वंदे गंगाधरमीशं रुद्रं पशुपतिमीशानं कलिकासे पूर्णातं कलिकासे पूर्णातं कलिकासे पूर्णातं। जय शंभो शिव गौरी शंकर जय शंभो शिव गौरी शंकर जय शंभो शिव गौरी शंकर जय शंभो। ओम नमः पार्वतीपते हर हर महादेव।